सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतोऽध्यायागुष्टपूरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वौदयित्पुरुषः पादोऽस्येहाभावात् पुनः ततो विश्वं व्यक्रामत् साशनानाशने अभि तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद् भूमिमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्मः शरद्धविः सप्तास्यासन् परिधयः त्रिसप्त समिदकृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तै यज्ञं बर्हिषि प्रौक्षन् पुरुषं जातमग्रतः तेन देवा यजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहुतः संवृतं वृषराज्यं पशुगुस्तागुश्चक्रे वायव्यान् अरण्याङ्ग्राम्यास्तये तस्मात् यज्ञात् सर्वहुतः ऋजः सामानि जज्ञिरे छन्दागुंसि।